दशमस्कन्धः अथ द्वाविंशोऽध्यायः फ्रम् श्लोका 16। श्रीभगवानुवाच। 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 भवत्यो यदि मे दास्यः। भवत्यो यदि मे दास्यः। भवत्यो यदि मे दास्यः। मयोक्तं वा करिष्यथ। मयोक्तं वा करिष्यथ। मयोक्तं वा करिष्यथ। अत्रागत्य स्ववासांसि। अत्रागत्य स्ववासांसि। अत्रागत्य स्ववासांसि। प्रतीच्छन्तु शुचिस्मिताः। प्रतीच्छन्तु शुचिस्मिताः। प्रतीच्छन्तु शुचिस्मिताः। श्रीभगवानुवाच। भवत्यो यदि मे दास्यः मयोक्तं वा करिष्यथ अत्रागत्य स्ववासांसि प्रतीच्छन्तु शुचिस्मिताः। ततो जलाशयात् सर्वा। ततो जलाशयात् सर्वा। ततो जलाशयात् सर्वा। वारिका शीतवेपिताः। दारिकाशीतवेपिताः। दारिकाशीतवेपिताः। पाणिभ्यां योनिमाच्छाद्य। पाणिभ्यां योनिमासाद्य। पाणिभ्यां योनिमासाद्य। प्रोतेरुशीतकर्षिताः। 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 ततो जलाशयात् सर्वा दारिकाशीतवेपिताः पाणिभ्यां योनिमासाद्य प्रोक्तेरुशीतकर्षिताः। भगवान् आहता वीक्ष्य। भगवान् आहता वीक्ष्य। भगवान् आहता वीक्ष्य। शुद्धभावः प्रसादिताः। शुद्धभावप्रसादितः। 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 स्कन्धे निधाय वासांसि। स्कन्धे निधाय वासांसि। स्कन्धे निधाय वासांसि। प्रेतः प्रोवाच सस्मितम्। प्रीतः प्रोवाच सस्मितम्। प्रीतः प्रोवाच सस्मितम्। भगवान् आहता वीक्ष्य शुद्धभावप्रसादितः स्कन्धे निधाय वासांसि प्रीतः प्रोवाच सस्मितम्। योऽयं विवस्त्राय तपो धृतव्रता। योऽयं विवस्राय तपो धृतव्रता। योऽयं विवस्राय तपो धृतव्रता। यगाहत एतत्ततु देवहेलनम्। यगाहत एतत्ततु देवहेलनम्। यगाहत एतत्ततु देवहेलनम्। बद्ध्वाञ्जलिं मूर्ध्न्यपनुत्तयें हसः। बद्धाञ्जलिं मूर्ध्न्यपनुत्तये हंसः। बद्धाञ्जलिं मूर्ध्न्यपनुत्तये हंसः। कृत्वा नमोधो वसनं प्रगृह्यताम्। कृत्वा नमोधो वसनं प्रगृह्यताम्। कृत्वा नमोधो वसनं प्रगृह्यताम्। योऽयं विवस्राय तपो धृतव्रता यगाहत एतत्तदेवहेलनम् बद्धाञ्जलिं मूर्ध्न्यपनुत्तये हंसः कृत्वा नमोधो वसनं प्रगृह्यताम्। इत्यच्युतेनाभिहिता व्रजाबला। इत्यच्युतेनाभिहिता प्रजाबला। इत्यच्युतेनाभिहिता प्रजाबला। मत्वा विवस्त्राप्लवनं रतच्युतिम्। मत्वा विवस्राप्लवनं व्रतच्युतिम्। मत्वा विवस्राप्लवनं व्रतच्युतिम्। तत्पूर्तिकामाः तत् अशेषकर्मणाम्। तत्पूर्तिकामाः तत् अशेषकर्मणा। तत्पूर्तिकामाः तत् अशेषकर्मणा। सा। साक्षात्कृतं नेमुः अवध्यमृग्यतः। साक्षात्कृतं नेमुः अवध्यमृग्यतः। साक्षात्कृतं नेमुः अवध्यमृग्यतः। इत्यच्युतेनाभिहिता प्रजाबला मत्वा विवस्त्राप्लवनं व्रतच्युतिम्। तत्पूर्तिकामाः तत् अशेषकर्मणा साक्षात्कृतं नेमुः अवध्यमृग्यतः। तास्तथा वनता दृष्ट्वा। तथा वनता दृष्ट्वा। तास्तथा वनता दृष्ट्वा। भगवान् देवकी सुतः। भगवान् देवकी सुतः। भगवान् देवकी सुतः। आसां सीताभ्यः प्रायच्छत्। आसां सीताभ्यः प्रायच्छत्। आसां सीताभ्यः प्रायच्छत्। करुणस्तेन तोषितः। करुणस्तेन तोषितः। करुणस्तेन तोषितः। तास्तथा वनता दृष्ट्वा भगवान् देवकी सुतः आसां सीताभ्यः प्रायच्छत्। करुणस्तेन तोषितः। दृढं प्रलब्धास्त्रपया च हापिताः। प्रलब्धास्त्रपया च हापिता। प्रलब्धास्त्रपया च हापिता। स्तोभिता क्रीडनवच्चकारिताः। प्रस्तोभिता क्रीडनवच्चकारिताः। प्रस्तोभिता क्रीडनवच्चकारिताः। वस्त्राणि चैवापहृतान्यथाप्यमुम्। वस्त्राणि चैवापहृतान्यथाप्यमुम्। वस्त्राणि चैवापहृतान्यथाप्यमुम्। तानाभ्यसूयन् प्रियसङ्गनिर्वृताः। तानाभ्यसूयन् प्रियसङ्गनिर्वृताः। तानाभ्यसूयन् प्रियसङ्गनिर्वृताः। दृढं प्रलब्धाः कृपया च हापिताः। प्रस्तोभिता क्रीडनवच्चकारिताः। वस्त्राणि चैवापहृतान्यथाप्यमुम्। तानाभ्यसूयन् प्रियसङ्गनिर्वृताः। परिधाय स्ववासांसि। परिधाय स्ववासांसि। परिधाय स्ववासांसि। श्रेष्ठसङ्गमसज्जिताः। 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 गृहीतचित्ता नो चेलुः। गृहीतचित्ता नो चेरुः। गृहीतचित्ता नो चेरुः। तस्मिन् लज्जायिते क्षणाः। लज्जायिते क्षणाः। तस्मिन् लज्जायिते क्षणाः। परिधाय स्ववासांसि। श्रेष्ठसङ्गमसज्जिताः। गृहीतचित्ता नो चेतुः। तस्मिन् लज्जायिते क्षणाः। तासा विज्ञाय भगवान्। तासां विज्ञाय भगवान्। तासां विज्ञाय भगवान्। स्वपादस्पर्शकाम्यया। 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 धृतव्रतानां सङ्कल्पम्। धृतव्रतानां सङ्कल्पम्। धृतव्रतानां सङ्कल्पम्। आह दामोदरो बलाः। आह दामोदरो बलाः। आह दामोदरो बलाः। तासां विज्ञाय भगवान् स्वपादस्पर्शकाम्यया धृतव्रतानां सङ्कल्पम् आह दामोदरो बलाः। सङ्कल्पो विदितः साध्यः। सङ्कल्पो विदितः साध्यः। सङ्कल्पो विदितः साध्यः। भवतीनामदर्शनम्। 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 मयानुमोदितः सोऽसौ। मयानुमोदितः सोऽसौ। मयानुमोदितः सोऽसौ। सत्यो भवितुमर्हति। सत्यो भवितुमर्हति। सत्यो भवितुमर्हति। सङ्कल्पो विदितः साध्यः। भवतीनामदर्शनम्। मयानुमोदितः सोऽसौ। सत्यो भवितुमर्हति। न मय्यावेशितधियाम्। मय्यावेशितधिया मय्यावेशितधिया। कामः कामाय कल्पते। कामः कामाय कल्पते कामः कामाय कल्पते। भर्जिता क्वथिता धाना। भर्जिता क्वचिदा धाना भर्जिता क्वचिदा धाना। प्रायो बीजाय नेष्यते। प्रायो बीजाय नेष्यते प्रायो बीजाय नेष्यते। न मय्यावेशितधिया कामः कामाय कल्पते भर्जिता क्वचिदा धाना प्रायो बीजाय नेष्यते। याता बला व्रजं सिद्धा। याताबलाव्रतं सिद्धा याताबलाव्रतं सिद्धा। मये मारंस्यत क्षपाः। मये मारंसक्षपाः मये मारंसक्षपाः। यद्बुद्धिश्य व्रतमिदम्। यद्बुद्धिश्य व्रतमिदं यद्बुद्धिश्य व्रतमिदं। केरुरार्याचनं सतीः। चेतुरायाचनं सतेः चेतुरायाचनं सतेः। याताबलाव्रतं सिद्धा मये मारंसक्षपाः यद्बुद्धिश्य व्रतमिदं चेतुरायाचनं सतेः। श्रीशुक उवाच। श्रीशुक उवाच श्रीशुक उवाच। यादिष्टा भगवता। विद्यादिष्टा भगवता विद्यादिष्टा भगवता। लब्धकामा कुमारिकाः। लब्धकामा कुमारिकाः लब्धकामा कुमारिकाः। ध्यायन्त्यः तत्पदाम्भोजम्। ध्यायन्त्यः तत्पदाम्भोजम् ध्यायन्त्यः तत्पदाम्भोजम्। यक्ष्रानिर्विविशुर्व्रजम्। कृष्णान्निर्विविशर्व्रजम् कृष्णान्निर्विविशर्व्रजम्। श्रीशुकोवाच इत्यादिष्टा भगवता लब्धकामा कुमारिकाः ध्यायन्त्यः कृष्णान्निर्विविशर्व्रजम्। ध्यायन्त्यः तत्पदाम्भोजम्। ध्यायन्त्यः तत्पदाम्भोजम् ध्यायन्त्यः तत्पदाम्भोजम् कृष्णान्निर्विविशर्व्रजम्। अत गोपैः परिवृतः। अथ गोपैः परिवृतः अथ गोपैः परिवृतः। भगवान् देवकी सुतः। भगवान् देवकीसुतः भगवान् देवकीसुतः। वृन्दावनाद् गतो दूरम्। वृन्दावनागतो दूरम् वृन्दावनागतो दूरम्। चारयङ्गासहाग्रजः। चारयङ्गासहाग्रजः चारयङ्गासहाग्रजः। अथ गोपैः परिवृतः भगवान् देवकीसुतः वृन्दावनागतो दूरम् चारयङ्गासहाग्रजः। निदाघार्कातपे तिग्मे। निदाघार्कातपे तिग्मे। छाया विश्वाभिरात्मनः। छायाभिः स्वाभिरात्मनः छायाभिः स्वाभिरात्मनः। आतपत्रायितान् वीक्ष्य। आतपत्रायितान् वीक्ष्य आतपत्रायितान् वीक्ष्य। विमानाः व्रजौकसः। मानाः व्रजौकसः मानाः व्रजौकसः। निदाघार्कातपे तिग्मे छायाभिः स्वाभिरात्मनः आतपत्रायितान् वीक्ष्य मानाः व्रजौकसः। हे स्तोककृष्णा हे हंसो। हे स्तोककृष्णा हे हंसो हे स्तोककृष्णा हे हंसो। श्रीरामन् सुबलार्जुन। श्रीरामन् सुबलार्जुन श्रीरामन् सुबलार्जुन। विशालर्षभ तेजस्विन्। विशालर्षभ तेजस्विन् विशालर्षभ तेजस्विन्। देवः प्रस्तवरूथप। देवप्रस्तवरोधव देवप्रस्तवरोधव हे स्तोककृष्ण हे हंसो श्रीरामन् सबलार्जुन विशालर्षभतेजस्विन् देवप्रस्तवरोधव। पश्यत एतान् महाभागान्। पश्यत एतान् महाभागान् पश्यत एतान् महाभागान्। परार्थैकान्तजीवितान्। परार्थैकान्तजीवितान् परार्थैकान्तजीवितान्। वातवर्षातपहिमान्। पादवर्षातपहिमान् पादवर्षातपहिमान्। सहन्तो वारयन्ति नः। हन्तो वारयन्ति नः सहनो वारयन्ति नः। पश्यत एतान् महाभागान् परार्थैकान्तजीवितान् वातवर्षातपहिमान् सहन्तो वारयन्ति नः। अहो येषां वरं जन्म। अहो येषां वरं जन्म अहो येषां वरं जन्म। सर्वप्राण्युपजीवनम्। सर्वप्राण्युपजीवनम् सर्वप्राण्युपजीवनम्। सुजनस्येव येषां वै। सुजनस्येव येषां वै सुजनस्येव येषां वै। विमुखा यान्ति नार्थिनः। विमुखा यान्ति नार्थिनः विमुखा यान्ति नार्थिनः। अहो येषां वरं जन्म सर्वप्राणुपजीवनम् सुजनस्येव येषां वै विमुखा यान्ति नार्थिनः। अत्र पुष्पफलच्छाया। पत्रपुष्पफलच्छाया पत्रपुष्पफलच्छाया। मूलवल्कलदारुभिः। मूलवल्कलदारुभिः मूलवल्कलदारुभिः। गन्धनिर्यासभस्मास्तितोक्मैः। निर्यासभस्मास्थितोक्मैः गन्धनिर्यासभस्मास्थितोक्मैः। कामान् वितन्वते। कामान् वितन्वते कामान् वितन्वते। पत्रपुष्पफलच्छाया मूलवल्कलदारुभिः गन्धनिर्यासभस्मास्थितोक्मैः कामान् वितन्वते। गन्धनिर्यासभस्मास्ति तोक्मै कामान् वितन्वते। गन्धनिर्यासभस्मास्ति तोक्मैः कामान् वितन्वते। एतावज्जन्म साफल्यम्। एतावज्जन्म साफल्यम् एतावज्जन्म साफल्यम्। देहिनामिह देहिषु। देहिनामिह देहिषु देहिनामिह देहिषु। प्राणैः अर्थैर्धिया वाचा। प्राणैः अर्थैर्धिया वाचा प्राणैः अर्थैर्धिया वाचा। ज्ञेय एवाचरेत् सदा। श्रेय एवाचरेत् सदा श्रेय एवाचरेत् सदा। एतावज्जन्म साफल्यम् देहिनामिह देहिषु प्राणैः अर्थैर्धिया वाचा श्रेय एवाचरेत् सदा। इति प्रवालस्तबक। प्रवालस्तबक इति प्रवालस्तबक। फलपुष्पदलोत्करैः। फलपुष्पदलोत्करैः फलपुष्पदलोत्करैः। तरूणां नम्रशाखानां। तरूणां नम्रशाखानां तरूणां नम्रशाखानां। मध्येन यमुनां गतः। मध्येन यमुनां गतः मध्येन यमुनां गतः। इति प्रवालस्तबक फलपुष्पदलोत्करैः तरूणां नम्रशाखानां मध्येन यमुनां गतः। तत्र गापाययित्वापः। तत्र गापालयित्वापः तत्र गापालयित्वापः। सुमृष्टा शीतला शिवाः। सुमृष्टा शीतला शिवाः सुमृष्टा शीतला शिवाः। ततो नृपः स्वयं गोपाः। ततो नृपः स्वयं गोपाः। ततो नृपः स्वयं गोपाः। कामं स्वादुपपुर्जलम्। कामं स्वादुपपर्जलम्। कामं स्वादुपपर्जलम्। तत्र गापाययित्वापः समृष्टा शीतला शिवा। ततो नृपः स्वयं गोपाः कामं स्वादुपपर्जलम्। तस्या उपवने कामम्। तस्या उपवने कामम्। तस्या उपवने कामम्। चारयन्तः पशून् नृप। चारयन्तः पशो नृप। चारयन्तः पशो नृप। रामौ उपागम्य। कृष्णरामो उपागम्य। कृष्णरामो उपागम्य। विधाता इदमब्रुवन्। धाता इदमब्रुवन्। धाता इदमब्रुवन्। तस्या उपवने कामम् चारयन्तः पशो नृप। कृष्णरामो उपागम्य क्षुधार्ता इदमब्रुवन्। इति श्रीमद्भागवते महापुराणे। श्रीमद्भागवते महापुराणे। इति श्रीमद्भागवते महापुराणे। पारमहंस्यां संहितायां दशमस्कन्धे। पारमहंस्यां संहितायां दशमस्कन्धे। पारमहंस्यां संहितायां दशमस्कन्धे। पूर्वार्धे गोपी वस्त्रापहारो नाम द्वाविंशोऽध्यायः। पूर्वार्धे।